സംസ്കൃതാഭിയാനം एकविंशत्युत्तरद्विसहस्रं प्रति स्वागतम्। सम्प्रति वार्तापत्रिकायाः द्वितीयः संस्कृतदिनमहोत्सवः भवति अयम्। सम्प्रति वार्तापत्रिकायाः द्वितीयः संस्कृतदिनमहोत्सवः भवति अयम्। महोत्सवे अस्मिन् भागभाक्भ्यः संस्कृतकुसुमेभ्यः प्रियछात्रेभ्यः प्रथमं स्वागतं व्याहरामि। प्रियछात्राः, अयं कार्यक्रमः भवतः उद्दिश्य भवति। युष्माकं सुखाय हिताय च प्रयत्नं कर्तुं वयं सर्वे सन्तुष्टाः भवामः। अद्य अस्मिन् कार्यक्रमे आध्यक्ष्यं वोढुं कुतूहलेन समागतः अस्ति महामहोपाध्यायः डॉक्टर गंगाधरन् नायर महोदयः। अयं महोदयः भारतस्य राष्ट्रपतिना संस्कृतमातुः सेवायै पुरस्कृतः अस्ति। एतस्मै महोदयायै संस्कृताभियानम् एकविंशत्युत्तरद्विसहस्रं नाम विश्व संस्कृत दिन महोत्सवं प्रति स्वागतं व्याहरामि। महोदयः अधुना स्वभाषणेन अस्मान् प्रचोदयति। वन्दे संस्कृतमातरं। प्रिय सुहृदः, अद्य अन्ताराष्ट्रिय संस्कृतदिन महोत्सवः। अत्र संस्कृताभियानम् इदानीम् उद्घाट्यते। उद्घाटनाय प्रथितः वार्तावाचकः प्रथितपण्डितः श्री बलदेवानन्दसागरः समुपस्थितः अस्ति। तद्वत् दूरदर्शने आकाशवाण्यां च वार्ता अवतारणेन प्रसिद्धौ सुनील जोशी, युवराज भट्टराई इति महापुरुषौ अपि अत्र समुपस्थितौ। पुनः शैक्षणिकक्षेत्रे प्रथितौ नारायणन्कुट्टी, तद्वत् रामचन्द्रन् इति महान्तौ अपि अत्र समुपस्थितौ। एतादृशस्य कार्यक्रमस्य सहायकः रविकुमारः, पुनः कार्यक्रमस्य समायोजकः अय्याम्पुळ हरिकुमारः। एते सर्वे अत्र समुपस्थिताः। किमर्थम्? अत्र विद्यालयछात्राणां विविधकार्यक्रमाः सन्ति। संस्कृतदिनस्य सम्यक् आचरणाय ये बालकाः यथावत् विविधकार्यक्रमाणाम् अवतारणं कुर्वन्ति, केचित् नाटकानाम् अंशान् अभिनयन्ति, केचित् च कविताः वाचयन्ति, अपरे गीतकम् आलपन्ति। अभिनयः अस्ति, गानमस्ति, पद्यपारायणमस्ति। एवञ्च बहुविधाः कार्यक्रमाः अत्र सन्ति। संस्कृतं
केवलं पुस्तकपठनेनैव साध्यमिति इदानीं न कोऽपि चिन्तयति। न केवलं पुस्तकपाठनं, न केवलं पुस्तकपठनम् इति द्वयमेव विद्यालयेषु आवश्यकमिति अस्माकं चिन्ता नास्ति। अय्याम्बुड हरिकुमारः चिन्तितवान्, अस्माकं बालकाः बालिकाश्च स्वकीयं सामर्थ्यम् अर्थात् संस्कृतप्रयोगकौशलं प्रकाशयन्तु इति। अन्तर्जालं कार्यक्रमाः प्रचाल्यन्ते इत्यतः दूरे प्रदेशेषु विद्यमानाः अपि अत्र भागं गृहीतुं शक्नुवन्ति। हरिकुमारस्य प्रयासः अतीव प्रशंसनीयः, तेजस्वी च। एतादृशस्य प्रकल्पस्य आविष्काराय हरिकुमारः अभिनन्दनमर्हति। पुनः पुस्तकपठनात् बहिः अपि प्रायोगिकरङ्गे संस्कृतकार्यम् अस्ति इत्यपि जनाः अवगच्छन्ति। एतादृशकार्यक्रमस्य सम्यक् प्रचारः भवतु, एवं संस्कृतमपि जनानां मनस्सु प्रतिष्ठितं भवतु। संस्कृतस्य विकासाय अस्माकं सर्वेषामपि प्रयत्नः सफलः भवतु। अहम् एतान् बालकान् तद्वत् एताः बालिकाः अभिनन्दामि। वस्तुतः संस्कृतस्य भविष्यत् एतेषां बालकानां युवकानां च हस्तेषु सुरक्षितमस्ति। तेषां प्रोत्साहनं कुर्वन्तः परदेवानन्दसागरप्रभृतेः महान्तः अपि संस्कृतस्य विकासाय, प्रचाराय, प्रसाराय च साहाय्यम् आचरन्ति। एवञ्च सर्वेषामपि सहयोगेन वयं संस्कृतम् अग्रे नेष्यामः। एवञ्च संस्कृते या संस्कृतिः निहिता अस्ति, तां संस्कृतिमपि अग्रे नेष्यामः। एवञ्च लोकस्य पुरतः वयं दर्शयिष्यामः। संस्कृतम् इदानीमपि जीवति, न केवलं जीवति, ऊर्जेन साकं जीवति संस्कृतं। तद्वत् अस्माकं संस्कृतिः अपि भारतीया या संस्कृतिः अस्ति, सर्वेषामपि समुन्नतेः प्रापणार्थं या संस्कृतिः अस्ति, सा संस्कृतिः अपि अन्यूना इदानीं वर्तते। तत्र ये सन्ति अत्र कार्यक्रमे, तद्वत् ये दर्शकाः सन्ति, तान् सर्वान् अपि अनुमोदामहे। शुभमस्तु। वयं प्रफुल्लितकुसुमानि भारतमातु पूजार्थं, वयं प्रफुल्लितकुसुमानि भारतमातु पूजार्थं, यद्यपि नानावर्णविभागा युगपत्कुर्मस्तत्पूजा। अस्यामृति खलु जातानि गङ्गाजलेन सिक्तानि, अस्यामृति खलु जातानि गङ्गाजलेन सिक्तानि। अत्रच्छाया महातरूणां सतां ऋषीणां ज्ञानवतां
सदा ऋषीणां ज्ञानवताम् गायामो वयमनवरतं ननु वन्दे मातरगीतमिदम् गायामो वयमनवरतं ननु वन्दे मातरगीतमिदम् स्वर्गादपि यत्श्रेष्ठं मन्ये अत्र जीवितं सुकृतमिदम् अत्र जीवितं सुकृतमिदम् वयं प्रफुल्लितकुसुमानि भारतमातुः यद्यपि नानावर्णविभागा युगपत् कुर्मः सत्पूजाम् संस्कृतलोके प्रसिद्धं नाम भवति बलदेवानन्दसागरः इति। संस्कृतस्य सुप्रचाराय इदानीमपि प्रयत्नं कुर्वन् अस्ति अयं महोदयः। संस्कृतमातुः सेवायै राष्ट्रपतेः पुरस्कारेण समादृतस्य श्री बलदेवानन्दसागर महोदयस्य कार्यक्रमस्य उद्घाटनाय स्वागतं करोमि। हरिः ओं नमो नमः। स्वागतमत्र भवतां सर्वेषामपि संस्कृतानुरागिणां सुधीजनानां छात्राणां संस्कृतानुरागिणां च सर्वेषां कृते अहं बलदेवानन्दसागरः। अद्य संस्कृतदिनम् इति सौभाग्यविषयोऽयम् अस्माकं सर्वेषां कृते। संस्कृतदिनं वर्षे एकवारम् आयोज्यते चेत् तत्तु परम् अस्माकं सर्वेषां कृते संस्कृतदिनं प्रतिदिनं संस्कृतदिनम् इति वक्तुं शक्यते। अत एव अहं कथयामि यत् अस्माभिः किं करणीयं, किं विचारणीयं, किम् आचरणीयम् इत्यादिकं संस्कृतदिने यदि सोपचारम् आयोज्यते चेत् तर्हि विशेषेण विचारणीयं, परिभावनीयम् इति। अत्र प्रसङ्गः अस्ति यत् सम्प्रति वार्ताः इति अन्तर्जालीयदैनिकवार्तापत्रेण अन्ताराष्ट्रीय संस्कृतदिन महोत्सवः आयोज्यते। अत एव अस्माभिः सर्वैरपि दिवसोऽयं विशेषेण आयोजनीयः इति। अत्र वर्तन्ते अनेके विद्वद्वरेण्याः, महामहोपाध्यायः डॉक्टर गंगाधर नायर महोदयः, सुनील जोशी महोदयः, युवराज भट्टराय महोदयः, अपरेपि सर्वेपि ये संस्कृतज्ञाः सन्ति, ये अन्ताराष्ट्रीय संस्कृत दिन महोत्सवे सहभागित्वं निर्वहन्ति। तत्तु अस्माकं हर्षविषयः वर्तते। अपि च हरिकुमार महोदयः, यो हि सम्प्रति वार्ताः इति दैनिकपत्रस्य सम्पादकः, अनेकान् प्रयत्नान् विदधाति। तस्मै अहं सुबहु वक्तुं शक्नोमि यत् स संस्कृतस्य प्रचारार्थम् अपि च संस्कृतं व्यावहारिकं कर्तुम् अनेकधा प्रयतते। तस्मिन् प्रसङ्गे अयम् अन्ताराष्ट्रीय संस्कृत दिन महोत्सवः अस्माभिः आयोज्यते। मम सौभाग्यं यत् अस्य महोत्सवस्य उद्घाटनं मया करणीयम् इति। अपि च संस्कृतदिनावसरे दिवसोऽयं प्रतिवर्षं श्रावणीपर्वणि आयोज्यते प्रशासनपक्षतः अनेकैः विद्यालयैः, महाविद्यालयैः, विश्वविद्यालयैश्च। अत एव अस्माभिः दिवसोऽयं सोत्साहं, सोल्लासं, सहर्षम् आयोजनीयः। परम् अत्र विशेषेण अस्माभिः विचारणीयं यत् केन प्रकारेण दिवसोऽयम् आयोजनीयः। अहं तु एवमेव कथयामि यत् अस्माकं राष्ट्रीयपक्षी मयूरः, अस्माकं राष्ट्रीयक्रीडा हॉकी इति वर्तते, अस्माकं राष्ट्रीयध्वजः अस्ति। तद्वत् संस्कृतभाषा राष्ट्रीयभाषा भवेत् इति। तदर्थम् अस्माभिः सर्वैः अस्मिन् दिने सङ्कल्पनीयं यत् तदर्थं वयं प्रयत्नं करिष्यामहे इति।
यतो हि संस्कृतस्य अधिकाधिकं व्यावहारिकः प्रयोगः भवति चेत् संस्कृतं नातिचिरं राष्ट्रियभाषापदे आरोढुं शक्नोति इति मम विश्वासः। अत एव अहं शुभकामनापुरस्सरं कथयामि, निवेदयामि, साग्रहम् अत्र भवतः विनिवेदयामि यद् भवन्तः सर्वेपि युवानः, छात्राः, बालाः, बालिकाः, विद्वांसः सर्वेपि एतदर्थं प्रयत्नान् विदध्युः इति। मम शुभकामनाः अवसरेऽस्मिन् भवन्तः सोल्लासं संस्कृतदिनम् आयोजयन्तु, अपि च संस्कृतं राष्ट्रभाषा भवेत् एतदर्थं प्रयत्नान् अपि कुर्वन्तु। धन्यवादाः, नमस्कारः। दीं ताननन दीं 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 तिरना दीं ताननन दीं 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 तिरना विलानतजं कनदिनन दीं ताननन दीं दीं तिरना विलानतजं कनदिनन दीं ताननन दीं दीं जम जम तना दिरद दीं ताननन दीं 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 तना पिल्लान तजम तन दिरद दीं ताननन दीं दीं दिरना पिल्लान तजम तन दिरद दीं ताननन दीं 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 पिल्लान तजम तन दिरद दीं ताननन दीं Perigidum, tum perigidum, nadirigidum, tum dirigidum, nadirigidum, dirigidani, nadirigidum, perigidum, tum perigidum, perigidum, nadirigidum, tum dirigidum, nadirigidum, dirigidani, tattitalangu, tadigudadiginadum, ding, tadigudadiginadum, ding, tadigudadiginadum, tananana, ding, ding, ding. गुरुभ्यो नमः। मम नाम अरुणा। अहं पञ्चमकक्षायां पठामि। अहम् एकं कथां वदामि। कथायाः नाम त्रिषितः काकः। एकः काकः त्रिषितः अस्ति। सः जलं पातुम् इच्छति। सः अत्र पश्यति, तत्र पश्यति, सर्वत्र पश्यति, कुत्रापि जलं नास्ति। एकत्र सः एकं घटं पश्यति। घटे स्वल्पं जलम् अस्ति। काकः जलं पातुं न शक्नोति। समीपे पाषाणानि सन्ति। काकः पाषाणानि एकैकशः घटे क्षिपति। जलम् उपरि आगच्छति। काकः जलं पिबति। प्रसन्नः भवति। आकाशे उत्पतति। एतस्याः कथायाः नीतिः उद्यमेन कार्याणि सिद्ध्यन्ति। धन्यवादः। संस्कृत भाषा अस्माकं भारतस्य संस्कृत्याः प्रगतेः साक्षीरूपेण अस्ति एषा भाषा। सर्वासां भाषाणां पोषिकारूपेण अस्ति एषा भाषा। अस्माकं भारतदेशे या कापि शिक्षा अस्ति सा अस्ति अनया भाषया। राज्यव्यवस्था अस्ति अनया भाषया। अर्थव्यवस्था अस्ति अनया भाषया। आरम्भतः अद्यपर्यन्तं यदि एका भाषा अस्ति अविच्छिन्ना, अविरता, निरन्तरा, सा अस्ति संस्कृतभाषा। अस्माकं भारतस्य सर्वस्यापि ग्रामस्य प्रत्येकमपि जनस्य समाना एका भाषा अस्ति, सा अस्ति संस्कृतभाषा। अस्य भाषायाः विशिष्टं महत्त्वं वर्तते। जयतु भारतं, जयतु संस्कृतम्। अद्य अहं श्रीशङ्कराचार्यविरचितं शिवलिङ्गाष्टकम् आलपामि।
ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभाषितशोभितलिङ्गं जन्मज दुःखविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम् देवमुनिप्रवरार्चितलिङ्गं कामदहं करुणाकरलिङ्गं रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम् सर्वसुगन्धिसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम् कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्जितपापविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम् देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिलेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं पराल्परं परमात्मकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम् शब्दानुकरणम् अवधारयामि। शुनकः भक्षति, मार्जारः मीवति, पिगः गायति, कुक्कुटः कूजति, कागः रडति, धेनुः क्रथन्ति, अज्जः क्रथन्ति, रेल् यानम्, आम्बुलेन्स् यानम्, संस्कृतप्रेमिणः सर्वेभ्यो मम सादरवन्दनानि। अस्माकं भारतस्य 75तमः स्वतन्त्रता महोत्सवः अस्माभिः आचरितः। इयं स्वातन्त्र्यता कथं प्राप्तम् इति अस्माभिः सदा मनसि स्थापनीया। स्वतन्त्रता प्राप्त्यर्थं नैके राष्ट्रे सेवावृतिनः नैजान् प्राणान् अत्यजन् तेषां राष्ट्राय हुतात्मनां त्यागशौर्यबलिदानादिकं नितरौ स्मृतिपटले स्थापयामः। इदं राष्ट्रे इदं न मम इति श्रुतिवचनं स्मारयेत्। तदा राष्ट्राय समर्पणभावं लक्ष्यीकृत्य अस्माकं समग्रभारते बालिका बालकाः स्वराष्ट्र स्नेहयुक्ताः भविष्यन्ति। लोकाः समस्ताः सुखिनो भवन्तु। जयतु भारतं, जयतु संस्कृति, जयतु संस्कृतं। धन्यवादः। महाकवि कालिदासस्य रघुवंशमहाकाव्ये द्वितीयसर्गात् कतिपयपद्यानि मया पारायणं क्रियन्ते। अलं महीपालतव श्रमेण प्रयुक्तमप्यस्त्रमितो वृथा स्यात् न पादपोन्मूलन शक्तिरम्भा शिलोश्चये मूर्च्छति मारुतस्य कैलासगौरवृषमारुरुक्षो पादार्पणानुग्रहं पूतपृष्ठम् अवेहि मां किङ्करमष्टमूर्ते कुम्भोदरं नाम निकुम्भतुल्यम् अमं पुरपश्यसि देवतारुं पुत्रीकृतौ स्ववृषभध्वजेन यो हेमकुम्भश्च निःसृतानां स्कन्दस्य मातुः पयसारसज्ञः कण्डूयमानेन कडं कदाचिद्वन्यद्युपेनो न मतितवकतुकस्य अदैनमद्रेस्तनया शुशोजा सेनान्यमालीडमिवासुरास्त्रै